अगण्यगुणमाद्यमव्ययम् अप्रमेयं अखिलजगत्सृष्टिस्थितिसंहारमूलं परमं परापरमानन्दं परात्मानं वरदं प्रणतोऽस्मि सन्दतं रामम् महितकटाक्षविक्षपितामरशुजम् दहितावधिसुखम् इन्दिरा मनोहर श्यामलं जडा मकुडोज्ज्वलं चापशरकोमलकराम्बुजं प्रणतोऽस्म्यहं रामं भुवनकमनीयरूपमेतं शतरविमासुरमभीष्टप्रदं शरणदम् सुरपादपमूलरचितनिलयनं सुरसञ्जयसेव्यं प्रणतोऽस्म्यहं रामं भवकान भवदहन नामधेयं भवपङ्कज भवमुखदैवतं देवं दनुजपतिकोटिसहस्रविनाशनं मनुजा भवभीविरहितं मुनिसेवितं परं भवसागरतरणाघ्रपोदकं नित्यं भवनाशायानिशं प्रणतोऽस्म्यहं रामम् गिरीशगिरिसुता हृदयाम्बुजावासं गिरिनायकधरं गिरिपक्षारिसेव्यं सुरसञ्जयननुजे पादं सुरपमणिनिभं प्रणतोऽस्म्यहं रामं परतारार्थ परिवर्जितमनीषिणां परपूरुषगुणपूदिसन्तुष्टात्मनां परलोकैकहितनिरतात्मना सेव्यं परमानन्दमयं प्रणतो सुन्दरविकसितवक्त्राम्बूर्वं स्मृतिगोचरमसिताम्बुदकळेवरं सितपङ्कजचारुनयरं रघुवरं क्षितिनन्दिनीवरं प्रणतोऽस्म्यहं रामम्